चरकसंहिता सूत्रस्थानम् 21ोऽध्यायः। अष्टौ निन्दितीयः। अथातोऽष्टौ निन्दितीयमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। इह खलु शरीरमधिकृत्य अष्टौ पुरुषा निन्दिता भवन्ति, तद्यथा अतिदीर्घश्च अतिह्रस्वश्च अतिलोमा च अलोमा च अतिकृष्णश्च अतिगौरश्च अतिस्थूलश्च अतिकृशश्चेति। तत्रातिस्थूलकृशयोर्भूय एवापरे निन्दितविशेषा भवन्ति। अतिस्थूलस्य तावदायुषो ह्रासो जवोपरोधः कृच्छ्रव्यवायता दौर्बल्यं दौर्गन्ध्यं स्वेदाबाधः क्षुदतिमात्रं पिपासातियोगश्चेति भवन्त्यष्टौ दोषाः। तदतिस्थौल्यमतिसम्पूर्णाद् गुरुमधुर शीतस्निग्धोपयोगादव्यायामादव्यवायाद् दिवा स्वप्नाद् हर्षनित्यत्वाद् अचिन्तनाद् बीजस्वभावाच्चोपजायते। तस्य ह्यतिमात्रमेदस्विनो मेद एवोपचीयते न तथेतरे धातवः। तस्मादस्यायुषो ह्रासः शैथिल्यात् सौकुमार्यात् गुरुत्वाच्च मेदसो जवोपरोधः शुक्राबहुत्वान् मेदसावृतमार्गत्वाच्च कृच्छ्रव्यवायता दौर्बल्यमसमत्वात् धातूनां दौर्गन्ध्यं मेदो दोषान् मेदसः स्वभावात् स्वेदनत्वाच्च मेदसः श्लेष्मसंसर्गाद् विष्यन्दित्वाद् बहुत्वाद् गुरुत्वाद् व्यायामासहत्वाच्च स्वेदाबाधः तीक्ष्णाग्नित्वात् प्रभूतकोष्ठवायुत्वाच्च क्षुदतिमात्रं पिपासातियोगश्चेति। भवन्ति चात्र मेदसावृतमार्गत्वाद् वायुः कोष्ठे विशेषतः चरन् सन्धुक्षयत्यग्निमाहारं शोषयत्यपि। तस्मात् स शीघ्रं जरयत्याहारै चातिकाङ्क्षति विकारांश्चाश्नुते घोरान् कांश्चित् कालव्यतिक्रमात्। एतावुपद्रवकरौ विशेषादग्निमारुतौ एतौ हि दहतः स्थूलं वनदावो वनै यथा। मेदस्यतीव संवृद्धे सहसैवानिलादयः विकारान् दारुणान् कृत्वा नाशयन्त्याशु जीवितम्। मेदो मांसातिवृद्धत्वाच्चलस्फिगुदरस्तनः अयथोपचयोत्साहो नरोऽतिस्थूल उच्यते इति। मेदस्विनो दोषा हेतवो रूपमेव च निर्दिष्टं वक्ष्यते वाच्यमतिकार्षे त्वतः परम्। सेवारूक्षान्नपानानां लङ्घनं प्रमिताशनं क्रियातियोगः शोकश्च वेगनिद्राविनिग्रहः। रूक्षस्योद्वर्तनं स्नानस्याभ्यासः प्रकृतिर्जरा विकारानुशयः क्रोधः कुर्वन्त्यतिकृशन्नरम्। व्यायाममतिसौहित्यं क्षुत्पिपासामयौषधं कृशो न सहते तद्वदतिशीतोष्णमैथुनम्। प्लीहा कासः क्षयः श्वासो गुल्मोर्षांस्युदराणि च कृशं प्रायोऽभिधावन्ति रोगाश्च ग्रहणीगताः। शुष्कस्फिगुदरग्रीवो धमनीजालसन्ततः त्वगस्थिशेषोऽतिकृशः स्थूलपर्वा नरो मतः। सततं व्याधितावेतावतिस्थूलकृशौ नरौ सततं चोपचर्यौ हि कर्शनैर्ब्रूहणैरपि। स्थौल्यकार्ष्ये वरं कार्ष्यं समोपकरणौ हि तौ यद्युभौ व्याधिरागच्छेत् स्थूलमेवातिपीडयेत्। सममांसप्रमाणस्तु समसंहननो नरः दृढेन्द्रियो विकाराणान्न बलेनाभिभूयते। क्षुत्पिपासातपसः शीतव्यायामसंसहः
समपक्ता समजरः सममांसचयो मतः। गुरुचातर्पणै चेष्टं स्थूलानां कर्षणं प्रति कृशानां ब्रूहणार्थै च लघुसन्तर्पणै च यत्। वातघ्नान्यन्नपानानि श्लेष्ममेदोहराणि च रूक्षोष्णा बस्तयस्तीक्ष्णा रूक्षाण्युद्वर्तनानि च। गुडूची भद्रमुस्तानां प्रयोगस्त्रैफलस्तथा तक्रारिष्टप्रयोगश्च प्रयोगो माक्षिकस्य च। विडङ्गन्नागरं क्षारः काललोहरजो मधु यवामलकचूर्णै च प्रयोगः श्रेष्ठ उच्यते। बिल्वादिपञ्चमूलस्य प्रयोगः क्षौद्रसंयुतः शिलाजतुप्रयोगश्च साग्निमन्थरसः परः। प्रशातिका प्रियङ्गुश्च श्यामाका यवका यवाः जूर्णाह्वाः कोद्रवा मुद्गाः कुलत्थाश्चक्रमुद्गकाः। आढकीनानि च बीजानि पटोलामलकैः सह भोजनार्थं प्रयोज्यानि पानै चानुमधूदकम्। अरिष्टांश्चानुपानार्थे मेदो मांसकफापहान् अतिस्थौल्यविनाशाय संविभज्य प्रयोजयेत्। प्रजागरं व्यवायै च व्यायामै चिन्तनानि च स्थौल्यमिच्छन् परित्यक्तुं क्रमेणाभिप्रवर्धयेत्। स्वप्नो हर्षः सुखाशय्या मनसो निर्वृतिः शमः चिन्ता व्यवाय व्यायाम विरामः प्रियदर्शनम्। नवान्नानि नवं मद्यं ग्राम्यानूपौदकारसाः संस्कृतानि च मांसानि दधिसर्पिः पयांसि च। इक्षवः शालयो माषा गोधूमा गुडवैकृतं बस्तयः स्निग्धमधुरास्तैलाभ्यङ्गश्च सर्वदा। स्निग्धमुद्वर्तनं स्नानं गन्धमाल्यनिषेवणं शुक्लं वासो यथाकालं दोषाणामवसेचनम्। रसायनानां वृष्याणां योगानामुपसेवनं हत्वातिकार्ष्यमाधत्ते नृणामुपचयं परम्। अचिन्तनाच्च कार्याणां ध्रुवं सन्तर्पणेन च स्वप्नप्रसङ्गाच्च नरो वराह इव पुष्यति। यदा तु मनसि क्लान्ते कर्मात्मानः क्लमान्विताः विषयेभ्यो निवर्तन्ते तदा स्वपिति मानवः। निद्रायत्तं सुखं दुःखं पुष्टिः कार्श्यं बलाबलं वृषता क्लीबता ज्ञानमज्ञानै जीवितं न च। अकालेति प्रसङ्गाच्च न च निद्रा निषेविता सुखायुषी परा कुर्यात् कालरात्रिरिवापरा। सैव युक्ता पुनर्युङ्क्ते निद्रा देहं सुखायुषा पुरुषं योगिनं सिद्ध्या सत्या बुद्धिरिवागता। गीताध्ययनमध्यस्त्रीकर्मभाराध्वकर्षिताः अजीर्णिनः क्षताः क्षीणा वृद्धा बालास्तथा बलाः। तृष्णातिसारशूलार्ताः श्वासिनो हिक्किनः कृशाः पतिताभिहतोन्मत्ताः क्लान्ता यानप्रजागरैः। क्रोधशोकभयक्लान्ता दिवा स्वप्नोचिताश्च ये सर्व एते दिवा स्वप्नं सेवेरन् सार्वकालिकम्। धातुसाम्यं तथा ह्येषां बलै चाप्युपजायते श्लेष्मा पुष्णाति चाङ्गानि स्थैर्यं भवति चायुषः। ग्रीष्मे त्वादानरूक्षाणां वर्धमाने च मारुते रात्रीणां चातिसंक्षेपात् दिवा स्वप्नः प्रशस्यते। ग्रीष्मवर्ज्येषु कालेषु दिवा स्वप्नात् प्रकुप्यतः श्लेष्मपित्ते दिवा स्वप्नस्तस्मात् तेषु न शस्यते। मेदस्विनः स्नेहनित्याः श्लेष्मलाः श्लेष्मरोगिणः दूषीविषार्ताश्च दिवा न शयीरन् कदाचन। हलीमकः शिरःशूलं
स्थैमित्यं गुरुगात्रता अङ्गमर्दोऽग्निनाशश्च प्रलेपो हृदयस्य च शोभारोचकरुल्लास पीनसार्धावभेदकाः कोठारुः पीडकाः कण्डूस्तन्द्रा कासो गलामयाः स्मृतिबुद्धिप्रमोहश्च संरोधः स्रोतसाञ्ज्वरः इन्द्रियाणामसामर्थ्यं विषवेगप्रवर्तनम् भवेन्नृणां दिवास्वप्नस्याहितस्य निषेवणात् तस्माद्हिताहितं स्वप्नं बुद्ध्वा स्वप्यात् सुखं बुधः रात्रौ जागरणं रूक्षं स्निग्धं प्रस्वपनं दिवा अरूक्षमनभिष्यन्ति त्वासीनप्रचलायितम् देहवृत्तौ यथाहारस्तथा स्वप्नः सुखो मतः स्वप्नाहारसमुत्थे च स्थौल्यकार्ष्ये विशेषतः अभ्यङ्गोत्सादनं स्नानं ग्राम्यानूपौदकारसाः शाल्यन्नं सदधिक्षीरं स्नेहो मद्यं मनः सुखम् मनसोऽनुगुणा गन्धाः शब्दाः संवाहनानि च चक्षुषोस्तर्पणल्लेपः शिरसो वदनस्य च स्वास्तीर्णं शयनं वेश्म सुखं कालस्तथोचितः आनयन्त्यचिरान्निद्रां प्रनष्टा या निमित्ततः कायस्य शिरसश्चैव विरेकश्छर्दनं भयं चिन्ता क्रोधस्तथा धूमो व्यायामो रक्तमोक्षणम् उपवासोऽसुखाशय्या सत्त्वौदार्यन्तमोजयः निद्राप्रसङ्गमहितं वारयन्ति समुत्थितम् एत एव च विज्ञेया निद्रानाशस्य हेतवः कार्यङ्कालो विकारश्च प्रकृतिर्वायुरेव च तमोभवा श्लेष्मसमुद्भवा च मनःशरीरश्रमसम्भवा च आगन्तुकी व्याध्यनुवर्तिनी च रात्रिस्वभावप्रभवा च निद्रा रात्रिस्वभावप्रभवा मताया तां भूतधात्रीं प्रवदन्ति तज्ज्ञाः तमोभवामाहुरघस्य मूलं शेषाः पुनर्व्याधिषु निर्दिशन्ति तत्र श्लोकाः निन्दिताः पुरुषास्तेषां यौ विशेषेण निन्दितौ निन्दिते कारणं दोषास्तयोर्निन्दितभेषजम् येभ्यो यदा हिता निद्रा येभ्यश्चाप्यहिता यदा अतिनिद्राया निद्राय भेषजं यद्भवा च सा या या यथा प्रभावा च निद्रा तत्सर्वमत्रिजः अष्टौ निन्दितसङ्ख्याते व्याजहार पुनर्वसुः इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने अष्टौ निन्दितीयो नाम 21तमोऽध्यायः।